प्यारे भक्तों, आज बुधवार का दिन भगवान गणेश जी को समर्पित है। आज के दिन गजानन महाराज की पूजा अर्चना व गजानन महाराज के मंत्रों का जाप या श्रवण विशेष लाभदायक होता है, क्योंकि भगवान गणेश जी बुद्धि, समृद्धि और धन या स्वयंभव को प्रदान करने वाले देवता हैं। साथ ही भगवान गणेश जी को विघ्नहर्ता भी कहा गया है। आपका बड़े से बड़ा दुहक भी गजानन महाराज पल भर में दूर कर देते हैं। तो अगर आप धन की कमी से परेशान हैं, बढ़ते कर्ज से हैं, बीमारी से परेशान हैं, शादी विवाह में आ रही अड़चनों से परेशान हैं, धंधा व्यापार न चलने से परेशान हैं, तो आज से ही भगवान गणेश जी के इस चमत्कारी दिव्य मंत्र का प्रतिदिन 108 बार जाप या स्मरण प्रारंभ कर देना। सभी समस्याएं पलक झपकते ही दूर हो जाएंगी। प्रिय भक्तों, गणेश जी का यह मंत्र इतना शक्तिशाली है कि अगर आप इसे सच्चे मन से पूरे विश्वास के साथ पूरा 108 बार सुन भी लेंगे, आपको वही लाभ प्राप्त होगा जो जाप करने से प्राप्त होता है। यानी इस मंत्र के स्वर्ण मात्र से ही आपके सभी कष्ट छू मंत्र हो जाएंगे। प्यारे भक्तों, आइए गजानंद महाराज के इस दिव्य मंत्र को सच्चे मन से कम 108 बार सुन लेते हैं। लेकिन उससे पहले सभी भक्तों से एक छोटा सा निवेदन है। वीडियो पसंद आए तो दिल से एक लाइक करिएगा और इसी तरह के कल्याणकारी वीडियो आगे भी देखने के लिए हमारे चैनल दिव्य दुर्लभ मंत्र जाप को सब्सक्राइब कर कमेंट में जय गणेश जी जरूर लिखें। मंत्र कुछ इस प्रकार से है, आइए श्रवण करते हैं। विदेह रूपम भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि। विदेह रूपं भवबंधहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामि।
विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि।
विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि।
विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुतं भजामि।